गन्धानुसारं च दर्शयामि श्रीसर्वभूतानां तामेव वैश्यां चावल छोड़ो तां वै सत्यविषयां तृप्ताय कृष्णाय गोविन्दाय नमः। पुष्पान्ते समर्प्याय नमो नमः। नानाफलन्याजायः फलान्ते समर्प्याय नमो नमः। नानाफलन्याजायः तृप्ताय कृष्णाय गोविन्दाय नमो नमः। ठीक है, अब भगवान गणेश जी को ध्यान करें, आह्वान करें उनका। ओम हरिओ महासुमशैवन्तश्च कपिलो गजाचरणका लंबोदरश्च विकटो विनाशो विनायकः धूम्रकेतुर्नागत्यो भालचन्द्रो गजानन द्वार सहितानि नामानि या प्रख्या प्रजापति विद्यारम्भे च प्रवेशे गगमित्र संग्रामे संकटे चैव भवितश्चायते। वक्रतुण्ड महाकाय कोटि सुसंप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। श्रीमन् महागणाधिपतये नमः। श्रीमन् महागणाधिपतये नमः। जल स्नानं समर्पयामि नमः। गन्धां विलेपयामि समर्पयामि नमः। चावल छोड़ना। अक्षतान्ते समर्पयामि नमः। नैवेद्यं निवेदयामि। ताम्बूल फलं ते शुद्धार्थं समर्पयामि नमः। उपवस्त्रं ते समर्पयामि नमः। नानाफलन्याजायाः फलं नानाफलन्याजायाः फलं ते समर्पयामि नमः। चंद्रमा मनसो जाता सूर्यो जाता श्रोताद्वार पुनश्च मुखारविंदु अजाता। प्रार्थना करिए गणेश जी के लिए। ओम विघ्नेश्वराय वरदाय सुरप्रियाय लंबोदराय सकलाय जगद्विताय नागाननाय श्रुत्यागिविभूषिताय गौरीसुताय गणनाथ नमो नमस्ते। गणेशावाभ्यां स्थापयामि नमो नमः। हाँ, करा दो। कहाँ मालूम जो ये है आप लगा दो, पूजा करा दो। उल्टे हाथ से रखना सर चावलों को और सीधे हाथ से ऐसे ऐसे चावल छोड़ते चलना अपने पितरों के नाम पे, अपने पितृश्वरों का ध्यान करना बुजुर्गों का। ओम लक्ष्मी नारायणाभ्याम नमः, सची पुरंदराभ्याम नमः, वाणी गिरवाभ्याम नमः, स्थान देवताभ्यो नमः, ग्राम देवताभ्यो नमः, वास्तु देवताभ्यो नमः, कुल देवताभ्यो नमः, इष्ट देवताभ्यो नमः, सर्वेभ्यो पीठेभ्यो नमः, सर्वेभ्यो ऋषिभ्यो नमः, सर्वेभ्यो ब्राह्मणेभ्यो नमः, श्री महासरस्वती नमः, ये पीछे वाला कमरा है क्या? कमलेभ्यो नमः, सिद्धिबुद्धि सहिताय श्रीमन् महागणाधिपतये नमः। प्रार्थना करनी है। ओम गौरी पद्मा सती मेघा सावित्री विजयाद्या देवसेना सुधा मातरो लोकमातरो इष्टि पुष्टि तथा तुष्टि आत्मन कुल देवता इति षोडशोपचार पूजयेत। जल स्नानं ते समर्पयामि नमो हाँ भैया। गन्धां विलेपयामि समर्पयामि नमो नमः। अक्षतां ते समर्पयामि नमो नमः। नैवेद्यां निवेदयामि, नैवेद्यां निवेदयामि। ताम्बूल पुंगी फलां ते शुद्ध्यार्थं समर्पयामि नमो नमः। पुष्पान्ते समर्पयामि नमो नमः। नानाफलन्याजायाः फलां ते समर्पयामि नमो नमः। चंद्रमा मनसो जातः सूर्यो जायत श्रोताद्वारश्च मुखारविंदु अजायत, मुखारविंदु अजायत। उल्टी हाथ पर रखना सब नवग्रह देवताओं के लिए छोड़ना। ओम सोमाय नमः, ओम भौमाय नमः, ओम बुधवे नमः, ओम गुरुवे नमः, ओम ग्रहवे नमः, ओम शनिवे नमः, ओम सूर्याय नमः, ओम राहुवे नमः, ओम केतवे नमः। प्रार्थना करिए। ओम ब्रह्मा मुरारी त्रिगुणांतकारी भानु शशि भूमि सुतो बुधस्य गुरोश्च शुक्र शनि राहु केतव सर्वे ग्रहा शांति करा भवन्तु। नवग्रह देवताभ्यां नमो नमः। जल स्नानं ते मंद भैया। नमो नमः। गंगां विलेपयामि साइड में देख। नमो नमः। अक्षतां ते समर्पयामि नमो नमः। नैवेद्यां निवेदयामि, नैवेद्यां निवेदयामि। ताम्बूल पुंगी फलान्ते मुख शुद्ध्यार्थं समर्पयामि नमो नमः। चंद्रमा मनसो जातः सूर्यो जायत श्रोतावात्माश्च मुखारविंदु अजायत नाना फलन्याजायनाभ्याम् आसीदन्तं त्वदीयं वस्तु गोविन्दं प्रत्येक गोविंदे तु नमः। नाभ्याम् आसीदन्तं आराम। ये तो पहले फोन में दोनों। लोकान कल्पयन्नः। चिया पर नाता नाता पर नाता। मिली डोली। ओम माल्यादीन सुगंधीनी छोड़ो। माल्यादीन सुगंधीनी जगत्ताय कृष्णाय गोविंदाय नमो नमः। शिवतरे वरिष्ठं सर्वकल्याण मूर्तिये भगवनं यादेयोपवीतं श्री गणेशं नमामि। जगत्ताय कृष्णाय गोविंदाय नमो नमः। कलश देवता का ध्यान करना सर। ओम कलशस्य मुखे विष्णु कंठे समास्ता मूले कमधर्मेदो जलवेदो ऋग्वेदो श्रवण गोत्रे दीपानि सप्तदीपा वसुंधरा ऋग्वेदो यजुर्वेदो सामवेदो श्रवण। श्री जलाधिनाथाय नमो नमस्ते। श्री जलाधिनाथाय नमो नमस्ते। जल स्नानं ते जल स्नानं ते समर्प्याय नमो नमः। पत्ता जो निकाल दो, डाली तुड़वा दो, लगा दो। अरे पूरी डाली ले आओ। पाँच हो गए। जल स्नानं ते समर्प्याय नमो नमः। गन्धां विलेपयामि समर्पयामि नमो नमः। अक्षतां ते समर्प्याय नमो नमः। नैवेद्यां निवेदयामि नैवेद्यां निवेदयामि। माल्यादीन सुगंधीनि जगत्ताय कृष्णाय गोविन्दाय नमो नमः। ॐ माल्यादीन सुगंधीनि जगत्ताय कृष्णाय गोविन्दाय नमो नमः। शिवतनैव शं प्रवकन्या मोदके समं कृष्णमामि। नारायण भगवान का ध्यान करिएगा। ओम शांताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं जगस्य संजीवनं समानं लक्ष्मीकान्तं कमलनयनं योग और इनके पास में वंदे भवभारं सर्वलोकैकनाथं सर्वलोकैकनाथं शुक्लां बलरामं देवं सर्वलोकसुन्दरं ध्यायति बोला। नारायण नमस्कृत्यं केशवं शिवराम नारायण जगत्ताय कृष्णाय सच्ची है। दक्षिणा नहीं ठीक है। अरे दक्षिणा नहीं बैठा दो भाई। ओम शांताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं जगत्सहस्रं देवं स्वांगं लक्ष्मीकान्तं कमलनयनं योग विज्ञानगम्यं वंदे भगवानं सर्वलोकैकनाथं। लक्ष्मी जी सहित नारायण भगवान आवाहन स्थापयामि नमो नमः। शंकर जी का ध्यान करिएगा। ओम नागेंद्रहाराय त्रिलोचनाय भस्मांगरागाय महेश्वराय नित्याय शुद्धाय दिगंबराय धर्मैकाराय नमः शिवाय यक्षस्वरूपाय जटाधराय प्रागस्थाय सनातनाय दिव्याय देवाय दिगंबराय धर्मैकाराय नमः शिवाय। शिवाय गौरी ब्रह्मानंद सूर्याय दक्षाधरणास्काय श्रीकंठाय ध्वजा धर्मैकाराय नमः शिवाय। श्री उमा सहित भगवान शंकर आवाहन स्थापयामि नमो नमः। देवी जी का ध्यान करिएगा। सर्वमंगल मांगल्ये, अच्छा यहाँ, सर्वमंगल मांगल्ये शिवे सर्वार्थ साधिके शरण्ये त्र्यंबिके गौरी नारायणी नमोस्तुते। जयंती मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमो अस्तुते। मैडम पाँच तो है इसमें। लगा दो। अब लगा दो उसमें। लगा दो आप। आम का पत्ते तो अच्छा इनका इनका बंधन बार बनवा दो। अरे बंधन बार भी बना 7 पत्ते 7 या 11 पत्ते। 11 7 मतलब दरवाजा गेट में बराबर। हाँ। 11 आम का 7 पत्ते आना भी ये और लगना चाहिए वो अच्छे से। 11 में है जाओ ये धावल है ये कला लेट कला को धावल बड़ी कला। करा ले इसमें सही चलना है। बढ़िया सा बंधन बार बोला एक 11 पत्ता लगाना। जल स्नानं ते समर्पयामि नमो नमः। गन्धां विलेपयामि समर्पयामि।